3 गोल सुपाड़ियाँ लिखी थी, जिसमें से 2 गोल सुपारी के गौरी गणेश बनाकर आप वहीं शिवलिंग के पास में उसको रख लीजिए। पार्थिव लिंग का निर्माण आपने कर लिया है, उसी का अभिषेक बड़े भाव से करेंगे और आनंद के साथ करें। कुछ थोड़ा बहुत अगर आगे पीछे होता है तो टेंशन ना ले, श्री शिवाय नमस्तुभ्यम बोलते रहें, बाबा का नाम लेते रहें, नमः शिवाय बोलते रहें, ओम नमः शिवाय बोलते रहें और बाबा का स्मरण करते रहें। अभिषेक प्रारंभ होगा। आप और हम सब विद्वत ब्राह्मणों के साथ में मिलकर इस पवित्र अवसर पर श्रावण की इस पवित्र शिवरात्रि का अभिषेक प्रारंभ करते हैं। एक बार प्रेम से, आनंद से हर हर महादेव। बोलिए गजानंद गणपति महाराज की जय। उमापति महादेव की जय। सदगुरुदेव भगवान की जय। हाथ जोड़ लीजिएगा। हाथ जोड़ करके अपने कुल देवी देवताओं का स्मरण करें, गुरु मंत्र का जाप करें। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनोहरि मंगलम भगवान शंभो मंगलम वृषभध्वज मंगलम पार्वतीनाथ मंगलाय तनोहर सर्वमंगल्य मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। विराजमनम। बाएं हाथ से सीधे हाथ में 3 बार जल लेकर के पी लीजिएगा। ओम केशवाय नमः। केशव पुनातु। ओम माधवाय नमः। माधव पुनातु। ओम नारायणाय नमः। नारायण पुनातु माम्। एक आचमनी जल लेकर के हाथ धो लीजिएगा। हस्तौ प्रक्षालनम अथ पवित्रीकरणम। अपने बाएं हाथ में अक्षत जल रखिएगा। सीधे हाथ से जल का मार्जन करें अपने ऊपर। ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरा शुचि। पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु पुण्डरीकाक्षः पुनातु माम्। दीपकं प्रज्वाल्य। आपके पास में दीपक रखा हुआ है, उसे प्रज्वलित करके अक्षत के ऊपर आग्नेय कोण में स्थापित कर दें। अक्षत पुष्प लेकर के दीपक का पूजन कर दीजिएगा। ओम दीप ज्योतिर परब्रह्म दीप ज्योतिर जनार्दन दीपो हरतु मे पापं पूजा दीप नमोस्तुते। दीपस्थ देवताभ्यो नमः। कर्म साक्षी दीपेभ्यो नमो नमः। एक आचमनी जल सीधे हाथ में रख लीजिएगा। ओम पृथ्वीति मंत्रस्य मेरु पृष्ठसिंह सुतलं छन्दः कूर्मो देवता आसन पवित्र करणे विनियोगः। अपने आसन के सामने छोड़ दीजिएगा। एक पुष्प में सब सामग्री लगा करके आसन के सामने पृथ्वी का पूजन कर दीजिए। ओम पृथ्वी त्वया धृता लोका देवी तुम विष्णु धृता त्वं च धारय मां देवी पवित्रं गुरुवासन। पृथिव्यै नमो नमः। धार शक्त्यै नमो नमः। अक्षतपुष्पाणं समर्पयामि। पवित्री धारणम। अपने सीधे हाथ की अनामिका उंगली में स्वर्ण की, चांदी की या कुश की या दुर्वा की रुद्री अंगूठी बना करके उसे धारण कर लीजिएगा। ओम पवित्रे स्थो वैष्णव्यो सविदुर्वः व्रजवोत्पन्ना नक्षत्रेण पवित्रेण सूर्यसरश्मिभिः तस्य ते पवित्रपते पवित्रपूतय तत्कामः पुने तस्य केयम्। शिखावंदनम। यजमान पुरुष वर्ग अपनी शिखा से स्पर्श करें, शिखा में गठान लगावें। सभी माताएं हाथ जोड़ें। ओम मानस्तो के तनये मान आयु मानो गोगमानो स्वे खुरीर्का मानो वीरानुद्रभाविनो पदीनभिगमन्तः शतमितमाहवामहे। शिखावंदनान्तेन हस्तौ प्रक्षालनम। एकाचमनी जल लेकर के हाथ धो लीजिएगा। यजमान भाले स्वस्ति तिलकम कुर्यात्। ओम सुचक्षा अहमक्षीभ्यां भूयाशगो सुवर्जामुखेन सुसकर्णाभ्यां भूयाशम्। परांतर्गतेन हस्तौ गंधाक्षतम गृहीत्वा अपने सीधे हाथ में अक्षत पुष्प ले लीजिएगा। अपने कुल देवी देवताओं का स्मरण करें, गुरु मंत्र का स्मरण करें, स्वस्ति वाचन मंगल मंत्रों को श्रवण करें। हरि ओम ॐ स्वस्ति न इन्द्रो वृजस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रगदस्वा मरुतः वृष्णिमातिरः सुभञ्जावानो विदधे कुजगमयः अग्निर्जुवा मनवः सूरचक्षसो विश्वे नो देवाय अवसा गमन्निहावद्रङ्कर्णेभिः शृणयाम देवा भद्रं पश्येमाक्षप्रजत्राः स्थिरैरङ्गै तुष्टुभागोस्तनो प्रवशेमहि देवहितं जदायुः शतमिन्नु शरदो वन्ति देवा जत्र न चक्राजुर्षन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीर्गतायुर्गन्तोः अदितिर्जोरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना यद्रजातमदिति जानतमं योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो वयं गुरु सन्नः गुरु प्रजाभ्यो भयन्नः प्रसुभ्यः भयन्नः सुशान्तर्भवतो सर्वारिष्टशान्तर्भवतो सकलोपद्रव सुशान्तर्भवतो अविघ्नमस्तो श्रीमन्महागणाधिपतये नमो नमः। गणेश जी महाराज के चरणों में छोड़ दीजिएगा। बाएं हाथ में अक्षत लीजिए, सीधे हाथ से नमः बोलते हुए, नमस्कार करते हुए, प्रणाम करते हुए दो दो अक्षत के दाने गणेश जी महाराज के चरणों में चढ़ाते जाएंगे। ओम श्रीमन महागणाधिपतये नमः। ओम लक्ष्मी नारायणाभ्याम नमः। ओम उमा महेश्वराभ्याम नमः। ओम वाणी हिरण्यगर्भाभ्याम नमः। ओम सची पुरंदराभ्याम नमः। ओम माता पितृ चरण कमलेभ्यो नमः। ओम इष्ट देवताभ्यो नमः। ओम कुल देवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम वास्तु देवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सर्वेभ्यो तीर्थेभ्यो नमः। ओम सर्वेभ्यो सागरेभ्यो नमः। ओम सर्वेभ्यो पर्वतेभ्यो नमः। ओम महर्षि आगबलकर्षभ्यो नमः। ओम परमेष्टि गुरुचरण कमलेभ्यो नमः। ओम महामृत्युंजय रुद्रदेवताभ्यो नमः। सीधे हाथ में रख लीजिएगा। रिद्धि बुद्धि सिद्धि सहिताय एतत्करम प्रधानाय सांगाय सपरिवाराय सायुधाय सशक्तिकाय सवाहिनाय सांब सदा शिवाय श्रीमन महागणाधिपतये नमो नमः। गणेश जी महाराज के चरणों में छोड़ दीजिएगा। हाथ जोड़ लें। हाथ जोड़ करके गंगणपते नमः मंत्र का जाप करें। ओम सुमुखश्चैकदन्तश्च कपिलो गजकर्णका लम्बोदरस्य विकटो विघ्ननाशो विनायक ओम रकेतुर्गणाध्यक्षो भालचन्द्रो गजानना वाधते तानि नामानि या पडेषणियादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटस्यैव विघ्नतस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अवीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहर तस्मै गणाधिपतये नमः। सर्वमङ्गल्यमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् येषां हृदयस्तु भगवान् मङ्गलायस्तनं हरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दिवरश्यामो हृदयस्थो न जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरा तत्र श्रीमदेवनुभूते ध्रुवानीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। ते सकल कल्याणं भाजनं यत्र जायते पुरुषमतमजम नित्यं व्रजामि शरणं हरे। सर्वेष्वारम्भ कार्येषु त्र्यस्त्री भुवनेश्वरा देवादित्यजनादित्य ब्रह्मेशान जनार्दन। विश्वेशं माधवं दुण्डं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिका। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरा। सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये। श्रीमन्महागणाधिपतये नमो नमः। अत संकल्पः। अपने सीधे हाथ की हथेली पर अक्षत, पुष्प, गोल सुपारी, 3 आचमनी जल, द्रव्य दक्षिणा रखिएगा। एक बार ओम, 3 बार विष्णु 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 भगवान नाम उच्चारण करें। ओम तथर्विष्णुस्तथा वारो नक्षत्रं विष्णुरेव च। योगस्य करणं विष्णु सर्वं विष्णुर्मयं जगत्। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञाः प्रवर्तमानस्य श्री ब्राह्मणोर्णी द्वितीय प्रार्धे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे 28तमे युगे कलयुगे कलिप्रथम चरणे भूर्लोके जम्बूद्वीपे भरतवर्षे भरतखंडे आर्यावर्तैकदेशान्तर्गत ब्रह्मवर्तैकदेशे मध्यप्रदेशे सीहोरमण्डलान्तर्गत कुबरेश्वर धाम प्रांगणे श्री सांब सदाशिव रुद्रदेवता सन्निधौ श्रीमन्नृपतिवीर विक्रमादित्य समयतः 2082 कालयुक्त नामने संवत्सरे संख्याः प्रभवादि संवत्सराणां मध्ये श्री सूर्येः दक्षिणायनेः वर्षा ऋतौ मुखमासेः श्रावणमासेः शुभेः कृष्णे पक्षे अद्य शुभपुण्यतिथौ चतुर्दशम्यां शुभपुण्यतिथौ बुधवासरेः अमुखनाम्नि नक्षत्रेः आर्द्रा उपरान्ते पुनर्वसुनाम्नि नक्षत्रेः अमुख योगेः अद्य अमुख योगेः अद्य शुभ योगेः व्याघात उपरान्ते हर्षण योगेः विष्टि उपरान्ते शकुनी नामने कर्णेः अमुख राशि स्थिते श्रीचंद्रेः मिथुन राशि स्थिते श्रीचंद्रेः अमुख राशि स्थिते श्री सूर्येः कर्क राशि स्थिते श्री सूर्येः अमुख राशि स्थिते देवगुरौ मिथुन राशि स्थिते देवगुरौ शेषेषु ग्रहेषु यथा यथा राशि स्थान स्थितेषु सत्सु एवं ग्रह गुणगण विशेषण विशिष्टायां सोपुण्यतिथौ गोत्रोच्चारः। सभी अपने गोत्र का उच्चारण करें। नामोच्चारः, अपने नाम का स्मरण करिएगा। सपरिवारस्य मम आत्मनः श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यर्थं मम ऐश्वर्यादि अभिवृद्ध्यर्थं अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्म्या चिरकाल संरक्षणार्थं सकल मन ईप्सित कामना संसिद्ध्यर्थं लोके वा सभायां राजद्वारे वा सर्वत्र यशो विजय लाभादि प्राप्त्यर्थं समस्त भय व्याधि जरा पीड़ा मृत्यु परिहार द्वारा आयु आरोग्य ऐश्वर्य आदि अभिवृद्ध्यर्थं तथा च मम जन्म राशि सकाशाद्धि केचिद् विरुद्ध चतुर्थ अष्टम द्वादश स्थान स्थित क्रूर ग्रहास्तैः सूचितं सूचिस्यमाणं च यत् सर्वारिष्ट तद्विनाश द्वारा सर्वदा तृतीय एकादश स्थान स्थित वच्छुभ फल प्राप्त्यर्थं पुत्र पौत्रादि संततिर विच्छिन्नं वृद्ध्यर्थं आदित्यादि नवग्रहे अनुकूलता सिद्ध्यर्थं इंद्रादि दश दिक्पाल प्रसन्नता सिद्ध्यर्थं आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध तापोप शमनार्थं धर्म अर्थ काम मोक्ष फल प्राप्त्यर्थं यथा ज्ञानं यथा मिलित उपचार द्रव्यैः पार्थवेश्वर रुद्रदेवता पूजनं अभिषेकं कर्माख्येन संकल्पः कर्महं करिष्ये। गणेश जी महाराज के चरणों में छोड़ दीजिएगा। एक आचमनी जल रखें। तदंगत्वेन घंटार्चनम दीपार्चनम च गणपत्यादिदेवतानां पूजनं च करिष्ये। ओम जज्जाग्रतो दूरमुदैति दैवन्तदुष्यतथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं मनः शिव संकल्पमस्तु। संकल्पं सिद्धिरस्तु, संकल्पं समृद्धिरस्तु, अविघ्नमस्तु। कलशार्चनम। अक्षत पुष्प लीजिएगा। आपके पास में जो कलश पात्र है उसमें सभी तीर्थों का ध्यान आवाहन करें। ओम तत्वाजामि ब्रह्मणा वन्दमान जजमानो हविर्भिः वर्णैः बोधरजकोशमानि आयुः प्रमोखिः। अस्मिन् कलशे वरुणाद्यावाहि देवताभ्यो नमः। ध्यानार्थे सर्वोपचारार्थे गंधाक्षतपुष्पाणं समर्पयामि। कलश पात्र के अंदर छोड़ दें। अपनी अनामिका उंगली को उस कलश पात्र के जल से स्पर्श करें। मत्समुद्रायां प्रदर्शयत धेनुमुद्रायामाच्छाद्य 8 बार बम वरुणाय नमः मंत्र का उच्चारण करिएगा। ओम बम वरुणाय नमः, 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 बम वरुणाय बम वरुणाय नमो नमः। पूजन सामग्रीं संप्रोक्षणम। उसी जल से अपनी पूजन सामग्री को पवित्र कर लीजिएगा। ओम आपो इष्टामयो भुवस्तान ऊर्जे ददातनामहेरणाय चक्षसे। भूतापसरणम। अपने सीधे हाथ में अक्षत लेकर के अपने ऊपर से दसों दिशाओं में छोड़ दीजिएगा। ओम अपक्रामन्तु भूतानि पिशाचा सर्वतो दिशं सर्वेषां अवरोधेन पूजा कर्म समारभे। पृथ्वी पूजनम। एक पुष्प में सभी प्रकार की सामग्री लगा करके अक्षत लेकर के पृथ्वी मैया का पूजन करें। ओम पृथ्वी त्वया धृता लोका देवी त्वं विष्णाधृता त्वं जदारे मां देवी पवित्रं गुरुजासन। पृथिव्यै नमः, धारशक्ति नमः, भूम्यै नमः। सर्वोपचारार्थे गंधाक्षतपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। आपके भगवान भोलेनाथ के आग्नेय कोण दिशा में जहाँ विराजमान है, आग्नेय कोण में आपने जो दीपक स्थापित किया है, दीप नारायण भगवान का पूजन करिएगा। ओम चंद्रमा मनसो जात चक्षुः सूर्यो अजायत सूत्राद्वायि च प्राणिशमुखादग्निरजायत। दीपस्य देवताभ्यो नमः, कर्म साक्षी दीपेभ्यो नमः। सर्वोपचारार्थे गंधाक्षतपुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। गरुड़ घंटी शंख नारायण भगवान का स्मरण करते हुए गणेश जी महाराज के चरणों में चढ़ाएंगे। ओम आगमार्थम तो देवानां गमनार्थम तो रक्षसां पांचजन्याय विद्महे पावमानाय धीमहि तन्नो प्रचोदयात्। कंठस्थ गरुड़ाय नमः, संकस्थ विष्णवे नमः। ध्यानं ध्यानार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। छोड़ दीजिएगा। पुनः अक्षत पुष्प लीजिएगा। गणेश जी महाराज माता गौरी जी का ध्यान आवाहन करेंगे। हरि ओम ओम गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसोमव्याहमजानि गर्वतमा अम्बे अम्बिके बालिके नमायति गचना सरस्वतिका सुप्रतिका श्री गणेशाम्बिकाभ्यां नमः। ध्यानं ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। गणेश जी महाराज के चरणों में छोड़ दीजिएगा। अपने दोनों हाथों से गणेश जी महाराज माता गौर जी को स्पर्श करके प्रतिष्ठा कर दीजिएगा। ओम अस्यै प्राणा प्रतिष्ठन्तु अस्यै प्राणा चरन्तु च यस्यै देवत्वमर्चायै स्वप्रतिष्ठिता वरदो भवो स्वागतो वरदो भवो। बोले गजानन गणपति महाराज की जय, गौरी मैया की जय। चार बार गणेश जी महाराज माता गौरी जी को शुद्ध जल से स्नान कराएं। ओम पाद्योर्पाद्यं समर्पयामि, हस्तयोरर्घं समर्पयामि, मुखे आचमनीयं समर्पयामि, सर्वांगे स्नानीयं जलं समर्पयामि। ओम शुद्धबालः सर्वशुद्धबालो मणिवारतस्विनः सीतः श्वेताक्षोरुणस्य रुद्राय पशुपतये कर्णायामाय वलिप्ता रुद्रा नभो रूपाः पार्जन्याः। श्री गणेशाम्बिकाभ्यां नमः। शुद्धोदकजलस्नानं समर्पयामि नमः। उपरान्तेन मिलित पंचामृत स्नानं। पंचामृत से गणेश जी महाराज माता गौरी जी को स्नान कराइएगा। ओम पंच श्री गणेशाम्बिकाभ्याम नमः। मिलित पंचामृत स्नानं समर्पयामि। मिलित पंचामृत स्नानान्तेन पुनराचमनीयं। पुनः शुद्धाचमनी जल चढ़ाइएगा। ओम देवश्यत्वा शुद्धोदक जल स्नानं समर्पयामि। उपरांतेन वस्त्रम, आपके पास में कुसुम मौली नाड़ा धागा रखा होगा, उसमें से थोड़ा सा निकाल करके गणेश जी महाराज माता गौरी जी को चढ़ा दीजिएगा। ओम युवा सुभाषा श्री गणेशाम्बिकाभ्याम नमो नमः। उपरांतर्गतेन यज्ञोपवीतं जनेऊ पहनाइएगा गणेश जी महाराज को। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेय सहजं पुरस्तादायुष्मग्नं हृदिमोजसोभ्रं यज्ञोपवीतं बलमस्तु तेजः। श्री गणेशाय नमः। यज्ञोपवीतं समर्पयामि। एक बार जल छोड़ दीजिएगा गणेश जी महाराज के यहाँ पर। यज्ञोपवीतान्तेन जलाचमनीयं समर्पयामि। चंद गंधनानुलेपनम, गणेश जी महाराज को चंदन लगाएं, माता गौरी जी को कुमकुम लगाइएगा। ओम त्वां गन्धर्वाय गणस्वामिन्द्र साम्राज्पतिः त्वामोकदेशो मो राजा विद्वान् क्षमाद्यमुच्यत। कुमकुमं कामनादिभ्यं कामनी काम संभव कुमकुमेन ततो देवा ग्रहणां परमेश्वर। उपरांतेन अलंकरणार्थे अक्षतान चावल चढ़ाइएगा। अक्षत गणेश जी महाराज माता गौरी जी के यहाँ पर। ओम छन्नमी मदन्त प्रियाय दोगत स्वगत स्वभानवो विप्रानविष्टयामति जो जान्मिन्द्रते हरि। पुष्पम फूल चढ़ाइएगा गणेश जी महाराज माता गौरी जी को। ओम माल्यादीनि सुगन्धिनी मालत्यादीनि वे प्रभो मया पुष्पाणि पूजातां प्रतिगृह्यता। पूर्वांकुरान दूबा का अंकुर तोड़ करके गणेश जी महाराज को अर्पित कर दीजिएगा। ओम कांडात् कांडात् परोरन्ति परुगः परुगस्वरी एवानो दूर्वे व्रतनु सहस्रेण सतेन च। गणेश जी महाराज माता गौरी जी को बिल्वपत्र चढ़ाइएगा। ओम नमो बिल्मिने च कवचने च नमो वर्मणे च परोदने च नमः धृताय च धृतसेनाय च नमो दुन्दुम्याय च हनन्याय च। उपरांतेन नाना परिमल द्रव्यम अबीर गुलाल गणेश जी महाराज माता गौरी जी के यहाँ चढ़ा दीजिएगा। ओम हिरव भोग हेतिं परिपादमानः स्तकनो बुद्ध्वा मयुनानि बुद्ध्वान् पुमान् पुमागोषं परिपातं स्वतः। श्री गणेशाम्बिकाभ्यां नमः। नाना परिमल द्रव्यम समर्पयामि। उपरांतेन सुगंधित द्रव्य गणेश जी महाराज माता गौरी जी को इत्र चढ़ाइएगा। ओम त्र्यंबकम यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। धूप दीप का दृश्य बता दीजिएगा गणेश जी महाराज माता गौरी जी को। धूप प्रज्वलित ना करी हो तो धूप प्रज्वलित कर ले, अगरबत्ती धूप बत्ती प्रज्वलित करें। ओम वनस्पति रसोद्भूतो गंधाढ्यो गंधोत्तमा आग्रेया सर्वदेवानां धूपोऽयं प्रतिगृह्यता। श्री गणेशाम्बिकाभ्यां नमः। धूपाग्रापयामि प्रत्यक्षकं दीपकं दर्शयामि। हस्तौ प्रक्षालनम, एक आचमनी जल लेकर के हाथ धो लीजिएगा। गणेश जी महाराज माता गौरी जी को नैवेद्य का भोग लगाएं। ओम अन्नपतेन्नश्यनो दैहनमी पशुस्मिनः प्रविदातारन्तारिकौर्जन्नो देहि दिपदे जातुकपदे। श्री गणेशाम्बिकाभ्यां नमो नमः। नैवेद्यं समर्पयामि नमो नमः। नैवेद्यांतेन ग्रास मुद्रा दिखाइएगा। ओम प्राणाय स्वाहा, ओम अपानाय स्वाहा, ओम व्यानाय स्वाहा, ओम समानाय स्वाहा, ओम उदानाय स्वाहा। जल आचमनी करिएगा। 4 बार जल पिलाएं गणेश जी महाराज माता गौरी जी को। ओम ब्रह्मणे नमः। मध्ये पाणीयमुद्रा पोषणम प्रक्षालनम प्रक्षालनम आचमनीयम जलम समर्पयामि। करोद्वर्तकम चंदनम, अपने दोनों हाथों की अनामिका उंगली में चंदन लगा करके गणेश जी महाराज माता गौरी जी को अर्पित करें। ओम अग्गुं सुनाते अगोसो व्रजतां बरुगा बरुहो गन्धसे सोमधुमदाय रसो अश्युतः। उपरांतेन ऋतुफलम, भगवान गणेश जी महाराज माता गौरी जी को फल अर्पित करें। ओम जाहा फल फलनीजाय फलाय पुष्पादाय समुद्मणिः बृहस्पति पतोस्तास्तानो मुञ्चन्तको हसः। श्री गणेशाम्बिकाभ्यां नमः। ऋतुफलम समर्पयामि। लौंग इलायची चढ़ा दीजिएगा, पान अर्पित कर दीजिएगा। ओम जत्पुरुषेण हविका मुखे ते तांबूलम समर्पयामि। तांबूलान्ते मुखशुद्ध्यर्थे आचमनीयम जलम समर्पयामि। एक बार जल छोड़ दीजिएगा। उपरांतेन द्रव्य दक्षिणायाम दक्षिणा चढ़ा दीजिए गणेश जी महाराज माता गौरी जी को। ओम जदत्तं जत्प्रादानं पूर्वं दक्षिणाः तदग्निवे स्वकर्मणः दुर्दैवे गुणो दत्त। द्रव्य दक्षिणायाम समर्पयामि आरारतक्यम। एक आचमनी में जल ले लीजिएगा। गणेश जी महाराज माता गौरी जी की आरती करेंगे। ओम कर्पूर गौरम करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। श्री गणेशाम्बिकाभ्यां नमः। जलेनारार्तक्यम समर्पयामि। हस्तौ प्रक्षालनम। एक आचमनी जल से हाथ धो लीजिएगा। हाथ धुल करके अक्षत पुष्प ले लीजिएगा हाथ में। हरि ओम जज्ञेन जज्ञमय जंत देवास्तानि धर्माणि प्रथमान्यासन्नाते अनागं महिमानः सचन्द्र यत्र भूपेशाद्याः सन्ति देवाः। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। ओम गणयम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात्। ओम नाना सुगंध पुष्पाणि यथा कालोद्भवानि च पदवाञ्जलिर्मया दत्ता ग्रहणा परमेश्वर। गणेशाम्बिकाभ्यां नमः। चरण कमले सूक्ष्म पूर्वक मंत्र पुष्पांजलिं समर्पयामि। चढ़ा दीजिएगा। अपने ऊपर से दोनों हाथों को घुमा करके प्रदक्षिणा कर लें। ओम यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। विशेष अर्घ्यम। विशेष अर्घ ले लीजिएगा। आपके पास में कुछ पात्र हो, पात्र ना हो तो आचमनी हो या चम्मच हो तो उसमें अक्षत चंदन पुष्प दुर्वा लेकर के गणेश जी महाराज माता गौरी जी को विशेष अर्घ प्रदान करेंगे। ओम यदि आपके पास में कोई वस्तु ना हो तो अक्षत आप भगवान के लिए अर्पित कर सकते हैं। ओम रक्ष रक्ष गणाध्यक्ष रक्ष त्रैलोक्य रक्षक भक्तानां वयं वरदा ताता भवार्णव। मातुर्कृपा सिन्धो साढ़ मातुर्गज प्रभो वरदस्तं वरं देहि वाञ्छितं वाञ्छितार्थं। कहिएगा ओम ओम अनेन अनेन सफल सफल अर्घेण अर्घेण फल दोस्तु फलदोस्तु वर दोस्तु वरदोस्तु सदा सदा मम मम श्री गणेशाम्बिकाभ्यां नमः। विशेषर्यं समर्पयामि। नमस्कारान प्रार्थयेत। अक्षत पुष्प ले लीजिएगा हाथ में। गणेश जी महाराज माता गौरी जी से क्षमा प्रार्थना करें। हे रिद्धि सिद्धि बुद्धि के दाता गजानन गणपति महाराज, आज हमने शिवरात्रि के पावन पर्व पर आपका पूजन किया। इस पूजन में किसी भी प्रकार से कोई कमियां रही हो तो उन्हें क्षमा करें। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय हृदयज्ञ विभूषिताय गौरी सुताय गणनाथ नमो नमस्ते। त्वं वैष्णवी शक्तिरनंत वीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्ति हेतु गणेश पूजने कर्म यन्यूनमधिकं कृतं तेन सर्वेण सर्वात्मा प्रसन्नोऽस्तु सदा मम। श्री गणेशाम्बिकाभ्यां नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थं नमस्कारान् समर्पयामि। बोल गजानन गणपति महाराज की जय। गौरी मैया की जय। एक आचमनी जल छोड़ दीजिएगा गणेश जी महाराज के चरणों में, माता गौरी जी के चरणों में। ओम अनेन कृतेन श्री गणेशाम्बिकयोः पूजन प्रियता नमः। श्री गणेशाम्बिकार्पणमस्तु। पुनर्हस्ते जलमादाय पुनः अपने सीधे हाथ के हथेली में जल रखिएगा। भगवान भोलेनाथ की पूजन करने से पूर्व विनियोग करेंगे। ओम अस श्री शिव पंचाक्षर मंत्रस्य वामदेव ऋषि अनुष्टुप छंदः श्री सदा शिवो देवता ओमकारो बीजम नमः शक्ति शिवाय इति कीलकम मम शाम्ब सदाशिव प्रीत्यर्थे न्यासे पार्थिवलिंग पूजने अभिषेके च विनियोगः। भोलेनाथ के समीप छोड़ दीजिएगा। सभी माताएं हाथ जोड़ें। पुरुष वर्ग न्यास करेंगे। अपने अंगों से अपने हाथ को स्पर्श करते जाएंगे। ओम वामदेव रसय नमः शिरसि। ओम अनुष्टुप छंदोभ्यो नमः मुखे। ओम सदाशिव देवताभ्यो नमः हृदि। आम बीजा नमः गुह्ये। हस्तौ प्रक्षाल्य हाथ धो लीजिएगा। ह्रीं शक्ते नमः पादयोः। हस्तौ प्रक्षाल्य हाथ धो लीजिएगा। क्रोम कीलका नमः सर्वांगेषु। उपरांतर्गतेन पुनर्हस्ते जलमादाय पुनः जल रखिएगा। अपने सीधे हाथ की हथेली में जल रख करके भगवान भोलेनाथ की प्राण प्रतिष्ठा से पूर्व विनियोग करेंगे। ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्म विष्णु रुद्रार्ष्यारगजो सामानी छंदांसि क्रियामय वपुः प्राणाख्या देवता आम बीजम ह्रीं शक्ति क्रोम कीलकम पार्थवेश्वर रुद्रदेव प्राण प्रतिष्ठापने विनियोगः। छोड़ दीजिए भगवान भोलेनाथ के यहाँ पर एक बिलपत्र ले लीजिएगा। मन में ऐसे सुंदर भाव रखें कि भगवान भोलेनाथ के दर्शन हमें शिवलिंग में हो रहे हैं। बड़े भाव से प्रेम से दर्शन करते हुए इस बिलपत्र को भगवान के अंगों से स्पर्श कराते जाएं। ओम ब्रह्म विष्णु रुद्रभ्यो नमः शिरसि। ओम अनुष्टुप छंदोभ्यो नमः मुखे। ओम प्राणाख्य देवताभ्यो नमः हृदि। ओम आम बीजा नमः गुह्ये। ह्रीं शक्तये नमः पादयोः। क्रोम कीलका नमः सर्वांगेषु। पूरे शरीर से घुमा करके उत्तर दिशा में छोड़ दीजिएगा। अपने बाएं हाथ में अक्षत रखिएगा। सीधे हाथ से भगवान की शिवलिंग के ऊपर अक्षतों को चढ़ाते जाएंगे। ओम आम ह्रीं क्रोम यम रम लम बम सम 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 मम सः सोऽहं शिवस्य प्राणाय प्राणाः। ओम आम ह्रीं क्रोम यम रम लम बम सम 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 मम सः सोऽहं शिवस्य जीवः स्थिताः। ओम आम ह्रीं क्रोम यम रम लम बम सम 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 मम सः सोऽहं शिवस्य सर्वेन्द्रियाणि वाङ्मनस्तचक्षुः श्रोत्रघ्राण जिह्वा प्राणपाद पायुपस्थानि आगत्य सुखं चिरं तिष्ठन्तु स्वाहा। सब छोड़ दीजिएगा। उपरांतेन 3 पुष्प रखिए बाएं हाथ में। जब हम आवाहयामि बोले तब आप एक एक करके चढ़ाते जाएंगे। ओम भूपुरुषम सांब सदा शिव आवाहयामि। स्थापयामि। ओम भुवः पुरुषम सांब सदा शिव आवाहयामि। ओम स्वाहा पुरुषम सांब सदा शिव आवाहयामि स्थापयामि पूजयामि च। पुनः अक्षत पुष्प लीजिएगा। नंदीश्वर महाराज का ध्यान आवाहन करें। ओम आयंगो प्रशिरक्रमेद सदन्मातरं पुरः पितरं जवेन स्वाहा। ओम नंदीश्वराय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे अक्षत पुष्पाणं समर्पयामि। छोड़ दीजिएगा। पुनः अक्षत पुष्प लीजिएगा। स्वामी कार्तिकेय महाराज का ध्यान आवाहन करें। ओम जदक्रन्दः प्रथमं जायमान उद्यन् समुद्रादुत्वा पुरी खात सेन सबक्षा हरिण सबाहु महिजातन्ते अर्पन्। स्वामी कार्तिकेयाय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा। वीरभद्र महाराज का ध्यान आवाहन करेंगे। ओम भद्रं कर्णे शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैर्दृष्टुभागो ततनो ब्रह्मसीमहि धीमहि तञ्जरायुः। वीरभद्राय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा। कुबेर महाराज का ध्यान आवाहन करें। ओम वयगुं सोम व्रते तव वनस्तनो गोवृतः प्रजावन्तः सचीमहि। कुबेराय नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प लीजिएगा। कीर्ति मुख महाराज का ध्यान आवाहन करेंगे। ओम ओजश्च मे सहश्च मे आत्मा च मे तनो च मे सर्म च मे परम च मेऽङ्गानि च मे स्थीनि च मे परोगुन्ति च मे शरीराणि च मे आयुश्च मे रजा च मे जगनी जरा च मे जनेन कल्पन्तां मा। कीर्ति मुखाय नमो नमः। ध्यानार्थे आवाहनार्थे आसनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। नागराज महाराज का ध्यान आवाहन करेंगे। ओम नमो तो सर्पेभ्यो जय के पृथ्वी मनोजयन्तर्गेदेभ्यः सर्वेभ्यो नमः। नागराजाय नमो नमः। ध्यानार्थे आवाहनार्थे आसनार्थे अक्षत पुष्पाणं समर्पयामि। पुनः अक्षत पुष्प ले लीजिएगा। भगवान भोलेनाथ के असंख्य रुद्र का ध्यान आवाहन करें। ओम असंख्याता सहस्राणि च रुद्रादि भूम्यामाति सहस्रयोजने वदनमानि तनमसि। सांब सदा शिवाय नमः। संख्यात रुद्रगणेभ्यो नमः। ध्यानार्थे आवाहनार्थे आसनार्थे पूजनार्थे अक्षत पुष्पाणं समर्पयामि। हाथ जोड़ लीजिएगा। हाथ जोड़ करके भगवान भोलेनाथ से प्रार्थना करें। हे भोलेनाथ भगवान, आप जहाँ कहीं भी हो हमारी इस मिट्टी की पार्थिव शिवलिंग में सपरिवार सहित आकर के विराजमान होकर के हमारे द्वारा जो पूजन अभिषेक किया जाएगा उसे स्वीकार करें। ॐ स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकम् भावत्तं प्रीतिभावेन लिंगेस्मिन् सन्निधिं कुरु। दोनों हाथों से परात को स्पर्श करके, पटियों को स्पर्श करके भगवान भोलेनाथ की प्रतिष्ठा करें। ॐ मनो ज्योतिर्जुगतामाजस्य बृहस्पतिर्जग्नमिमन्तनो देवाय प्रतिष्ठा शिवाय नमः। सुप्रतिष्ठिता वरदो भव। बोलो भोलेनाथ भगवान की जय। हर हर। अब भगवान भोलेनाथ का पूजन करेंगे। सर्वप्रथम शुद्ध जल से भगवान भोलेनाथ को स्नान कराइएगा। ओम शुद्धबालः सर्वशुद्धबालो मणिबालदयास्विनाः सेतः सेताक्षोरणस्ते रत्नाय वदवदये गणाजामाय बलवदा रुद्रानभोरूपाः पार्जन्याः। सांब सदा शिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। उपरांतेन पयः स्नानं, दूध से स्नान कराएंगे भगवान भोलेनाथ को। ओम पयः पृथिव्यां पयो गति कुपयो दिव्यन्तर्गे पयोदाः पयस्वतीः प्रतिसहसन्तु मह्यम्। सांब सदा शिवाय नमः। पयः स्नानं समर्पयामि। उपरांतेन पुनः शुद्धाचमनीयं जलं समर्पयामि। पुनः शुद्ध जल चढ़ा दीजिएगा। ओम उपास्मै गायता नरः पवमाना इन्दवे अभिदेवान् यक्षति। सांब सदा शिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। दधि स्नानं, भगवान भोलेनाथ को दधि स्नान कराएं। ओम दधिक्रावणो सांब सदा शिवाय नमः। दधि स्नानं समर्पयामि। पुनः शुद्ध जल चढ़ाइएगा। ओम इमं मे वरुणश्रुति सांब सदा शिवाय नमो नमः। शुद्धोदक जल स्नानं समर्पयामि। उपरांतेन घृत स्नानं, भगवान भोलेनाथ को घी से स्नान कराएं। ओम घृतं मिमिक्षे घृतमस्य योनिघृते श्रितो घृतं वशधामायनुगतवावहवदद्वद्वा घृतं प्रवक्षीयम्यम्। सांब सदा शिवाय नमो नमः। पार्थवेश्वराय नमः। घृत स्नानं समर्पयामि। पुनः शुद्ध जल से स्नान करा दीजिएगा। ओम देवस्य त्वा सवितुः प्रसवेश्वरोर्वाभ्यां। शुद्धोदक जल स्नानं समर्पयामि। उपरांतेन मधु स्नानं, भगवान भोलेनाथ को शहद से स्नान कराएं। ओम मधुपातारितायते मधुचरन्ति सिन्धवः मदीनः दन्तो गते मधुरतवतो गतो मधुवत्पादिवगुंरजः मदिद्योरस्तुनः पिता मधुमानो परद्वतिर्मधुमानतु सूर्यः मा दीर्घापो भवन्तु नः। सांब सदा शिवाय नमः। मधु स्नानं समर्पयामि। उपरांतेन पुनः शुद्ध जल भगवान को स्नान कराएं। ओम उपास्मै गायता नरः सांब सदा शिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि नमः। उपरांतर्गतेन शर्करा स्नानं, भगवान भोलेनाथ को शक्कर से स्नान कराइएगा। ओम सांब सदा शिवाय नमः। पार्थवेश्वराय नमः। शर्करा स्नानं समर्पयामि। उपरांतेन पुनः शुद्ध जल स्नानं। ओम देवस्य त्वा उपरांतेन मिलित पंचामृत स्नानं, शुद्ध जल से स्नान कराने के बाद में भगवान भोलेनाथ को पंचामृत से स्नान करा दीजिएगा। ओम पंचनद्यः सरस्वतीमपियन्ति स्रोतसः। मिलित पंचामृत स्नानं समर्पयामि। उपरांतेन पुनः शुद्धोदक जल स्नानं। मां देवस्य त्वा सवितुः सांब सदा शिवाय नमः। शुद्धोदक जल स्नानं समर्पयामि। गंधोदक स्नानं, एक कटोरी में या चम्मच में चंदन लेकर के जल मिला करके गंधोदक भगवान भोलेनाथ को स्नान कराइएगा। ओम गंधद्वारां दुराधर्षां सांब सदा शिवाय नमो नमः। गंधोदक स्नानं समर्पयामि। पुनः शुद्धोदक जल स्नानं, पुनः शुद्ध जल से भगवान भोलेनाथ को स्नान करा दीजिएगा। ओम देवस्य त्वा उपरांतेन इत्रोदक स्नानं, थोड़ा सा इत्र जल में मिला करके भगवान भोलेनाथ को स्नान करा दीजिएगा। ओम त्र्यंबकं यजामहे सुगन्धे पुष्टिवर्धनं मार्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात्। सांब सदाशिवाय नमः। त्रोदक स्नानं समर्पयामि। पुनः शुद्ध जल बढ़िया से भगवान भोलेनाथ को शुद्ध जल से स्नान करा दें, सब सामग्री दूर हो जाए। ओम शुद्ध बालः सर्वशुद्ध बालो रुद्राय पदपदये गण्डाजाम्बाय बलपदा रुद्रा नमो रूपा पार्जन्या। सांब सदाशिवाय नमो नमः। शुद्धोदक जल स्नानं समर्पयामि। एक फूल में सब प्रकार के चंदन लगा करके अक्षत लेकर के भगवान भोलेनाथ के लिए अर्पित कर दीजिएगा। ओम गंधर्वस्त्वा विश्वावसोः परिदधातु विश्वस्यारिष्टैः यजमानस्य परिधिरस्यारग्निर्ड ईडितः। शाम्ब सदाशिवाय नमो नमः। गंधाक्षतपुष्पाणिं समर्पयामि। गंध पुष्प धूप दीप का दर्श भगवान भोलेनाथ को बता दीजिएगा। धूप आग्रापयामि। प्रत्यक्षकम दीपकम दर्शयामि। हस्तौ प्रक्षालनम, हाथ धो लीजिए एक आचमनी जल से। हाथ धुलने के बाद में भगवान भोलेनाथ को नैवेद्य का भोग लगा दीजिएगा। ओम सांब सदाशिवाय नमः। नैवेद्यं समर्पयामि। नैवेद्यान्तेन ग्रासमुद्रायाम ओम प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, मुदानाय स्वाहा। जलाचमनी कर दीजिएगा। ओम ब्रह्मणे नमः। मध्ये पाणीयमुत्रा पोष्णमत् प्रक्षालनमुख प्रक्षालनम आचमनीयं जलं समर्पयामि। नमो नमः। करोद्वर्धकं चंदनं समर्पयामि। ऋतुफलम समर्पयामि। भगवान भोलेनाथ को फल चढ़ा दीजिएगा। ऋतुफलम समर्पयामि। उपरांतेन तांबूलम लौंग इलायची चढ़ा दीजिएगा। सांब सदाशिवाय नमः। तांबूलम समर्पयामि। उपरांतेन द्रव्य दक्षिणायाम भगवान भोलेनाथ को दक्षिणा चढ़ा दीजिएगा। द्रव्य दक्षिणायाम समर्पयामि नमः। नमस्कारान प्रार्थयेत। अक्षत पुष्प लेकर के भगवान भोलेनाथ से प्रार्थना करें, क्षमा प्रार्थना। ओम नमः संभवाय च मयो भवाय च नमः। शङ्कराय च मद्गराय च नमः शिवाय च शिवतराय च। सांब सदाशिवाय नमः। पार्थिवेश्वराय नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थम नमस्कारान् समर्पयामि। एक आचमनी जल छोड़ दीजिएगा। अनेन कृतेन सांब सदाशिव देवताभ्यो पूजन प्रियता नमः। सांब सदाशिवार्पणमस्तु। उत्तरे निर्माल्यम विसृज्य भगवान भोलेनाथ के यहाँ से एक फूल उतार करके उत्तर दिशा में छोड़ दीजिएगा। हस्तौ प्रक्षालनम, हाथ धो लीजिए एक आचमनी जल से। पुनः एक फूल में सब प्रकार के गंधाक्षत लगा करके भगवान भोलेनाथ के लिए अर्पित कर दीजिएगा। ओम गंधद्वाराम दुराधर्षां नित्यपुष्टां करीषणीमीश्वरीं सर्वभूतानां तां योपवेश्य। सांब सदाशिवाय नमः। नवीन पुष्पम गंधाक्षतम समर्पयामि। बोलो भोलेनाथ भगवान की जय। सभी माताएं हाथ जोड़ें, पुरुष वर्ग सभी न्यास करेंगे। ओम मनोज्योतिर्जुगतामाजस्य प्रतिष्ठा। ओम हृदयाय नमः। मभोदग्निः सविता प्रतिधेनु विवायति मुखासम्मायुवा प्रवयामुद्यानाः प्रवानवः सतेनाकमचों स्वाहा। ओम ऊर्ध्वानन्दवोर्धन् पृथिव्यापै स्वानरवर्तया जातमुनिं सम्राजमदञ्जनानामासन्नापात्रञ्जनन्ददेवासिकायैव कटं मर्माणि ते भ्रमणाच्छादयामि सोमस्वाराजामृतेनानुवस्तामारोर्वर्यो वृणस्ते गणोदयन्तन्मानुदेवापतन्तु कवचाय। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वस्वातो सम्बाहुव्यां धमनि सम्पदते द्यावा भूमि जनयन्ति वैकानि तत्रायैव सट। मानस्तोकेतन हेमानयायुगमानो गोगमानो स्वे गुरीरिकः मानो वीरानुर्भाविनो पधीरभगवन्तः सदविद्वामयस्त्राय फट। एक आचमनी जल लेकर के हाथ धो लीजिएगा। हाथ जोड़ करके भगवान भोलेनाथ से अनुमति लें कि बाबा हम आपका अभिषेक करेंगे, आप इसे स्वीकार कीजिएगा। ओम ध्याये नित्यं महेशं रजतगर्णिभं चारुचन्द्रावतंसां रत्नाकल्पोज्ज्वलाङ्गां परशुमृगभरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतमर्गणे व्याघ्रकृतिं वसानं विश्वाद्यं विश्वबन्धं निखिलवैहरं पञ्चवक्त्रं त्रिनेत्रं। बोलो भोलेनाथ भगवान की जय। श्री शिव अभिषेक पात्रम पूजयेत। आपके पास में अभिषेक करने के लिए कुछ पात्र होगा। तांबे का प्रयोग बिल्कुल ना करें, दूध तांबे के पात्र में ना डालें। आपके पास में चांदी, स्वर्ण, पीतल, कांस्य स्टील का पात्र हो तो उससे आप भगवान भोलेनाथ के ऊपर जलधार से बड़े सुंदर ओम नमः शिवाय श्री शिवाय नमः नमस्तुभ्यम मंत्र का उच्चारण करते हुए बड़े प्रेम से बाबा देवाधिदेव महादेव का अभिषेक करेंगे। बोलो भोलेनाथ भगवान की जय। अभिषेक पात्र में जल भर लीजिएगा। भगवान भोलेनाथ का अभिषेक प्रारंभ करेंगे। हरि ओम मा ओम भू ओम भुवा ओम स्वः ओम नमस्ते रुद्रमन्यभवतो दैकवे नमः बाहुयामदते नमः जाते रुद्रशिवातनोर्घोरा पापकासनी दयानस्तन्वासन्दमयागरि सन्दापजागते जाम घोङ्गरि सन्धस्ते मृगस्तवे शिवाङ्कृतां कुर्मा गुंसे पुरुकञ्जगदासवे नमस्ताद्वाग्रे साक्षापदामसि जतानः सर्वमपि तदनमगो सुमना तदाद्यवो तदगता प्रथमो देभ्यो विककाय हि सर्वाञ्च भयन्द्रवा ददातु धान्योदराचिः परासुवासो साम्रोरतवरोहतमङ्गलः तेन गुरुद्राविसोदकृताः सहस्रतो वेगां असौ जोपसृपति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदार्यः दृष्टो मृडयातिरः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीनुकेतो जयस्वारोहन्तेभ्यो कर्णमः प्रमोचतनमनस्तमयो राद्धो जामाजाचते हस्तिर्मः पराता भगवो विजन्दनो गवदनो वदल्यो बाणवानोदाने सन्नशाय कवयापुरसनखं देहि जाते त्रिवेणुष्टमस्ते बभूवते तनोः तयास्मान् वसतस्तोमयक्ष्मया परिभुजो परिते धन्वनो हेतिर्स्मां विलग्नपुष्पता अतो जयकुतस्तवारे स्मन्नते हितं मा अवतनष्टको तेन जल्यशल्यानामकाशभवनासुमनाभवानवदायुधायानाथतारणमेवाभ्यामदते नमो भाभ्यान्तवदन्मने मानो महन्तमदमानो अर्भकं मानो छन्दमदमानो क्षितं मा मानो वदेहि पितरमोदमादरमानाभ्यासन्मोदरीनिकः मानसो केतने मान्याय मानो गोकमानो स्वे कुरीरिकः मानो वीरानुद्रवामिनो बलिर्वन्दः सदविद्वामा नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च नमस्काराय च नमः शिवाय शिवतराय च हरिः ओम मा ओम स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः भोगाः स्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पयो गतिगुपयो दिव्यन्तरिक्षे पयोदाः वयस्पतिः प्रतिशाः तन्नो वयं विष्णोरराटमितु विष्णोः तपतेसो विष्णोः सूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णुवेत्ता ओम अग्निर्देवता भादो देवता सूर्यो देवता चन्द्रमा देवता वसुवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाता वै नमो नमः भवे भवे नाथ भवे भव स्वाम भवोद्वाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कल्पकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रवत्नाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोर घोरधरेभ्यो धरमेभ्यो धर्मधर्मेभ्यो नमस्ते अस्तु रुद्रोपेभ्यो तदुरसाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो मां शिवो नामासि स्वदितिस्ते पिता नमस्ते अस्तु मामहं देव सवितद्दुरितानि परासव जतपरन्तन्यासवद्योः शान्तिरन्तरजगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगतया शान्तिः व्रतमतया शान्तिस्वे देवाः शान्तिब्रह्मशान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः तामा शान्तिरेधि सर्वे कामायेकवेदानागुंसोजसां सर्वे कामे वै तद्वेदानागुंसेन विदन्ति ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु सांब सदा शिवार्पणमस्तु। अमृताभिषेकोऽस्तु अस्तु अमृताभिषेकः अमृताभिषेकं समर्पयामि। बोलो भोलेनाथ भगवान की जय। एक आचमनी जल रखिएगा हाथ में। ओम अनेन कृतेन श्री भवानी शंकर महारुद्रदेवताः अभिषेकर्मणाः प्रियतां नमः सांब सदा शिवार्पणमस्तु। पुनः यजमान वर्ग पुरुष वर्ग न्यास करें। माताएं सभी हाथ जोड़ें। त्र्यंबकं हृदयाय नमः यजामहे शिरसे स्वाहा सुगन्धिं पुष्टिवर्धनं सकाय मगध उर्वारुकवन्दनान् कवचाय मृत्युर्मोक्षीनि तत्रावगुणमामृतात् अस्त्राय फट। हाथ धो लीजिएगा। हाथ धुल करके हाथ जोड़ें। भगवान भोलेनाथ से क्षमा प्रार्थना करें। ओम करचरण कृतं वा कायजं कर्मजं वा श्रवणनेजं वा मानसं वा अपराधं भेदमभेदं वा सर्वभेद क्षमस्व जय जय करुणावधि श्री महादेव शंभो। सांब सदा शिवाय नमो नमः। बोलो भोलेनाथ भगवान की जय। शुद्ध जल से भगवान भोलेनाथ के लिए जल चढ़ाएंगे। शुद्ध जल से स्नान कराएंगे। उत्तरपूजनान्तेन शुद्धोदकजलस्नानम्। ॐ शुद्धबालः सर्वशुद्धबालो मणिबालदयास्विनः तेतः क्योर्णते रुद्राय पद्मदये गणाजामाय वरुद्रा नमो रूपाः पार्जन्याः। साम्ब सदाशिवाय नमः। शुद्धोदकजलस्नानं समर्पयामि। वस्त्रोपवस्त्रम, भगवान भोलेनाथ को वस्त्र चढ़ाइएगा। आपके पास में कुसुम मोली नाड़ा धागा रखा होगा, उसमें से थोड़ा सा निकाल करके भगवान भोलेनाथ को पहना दें। ओम युवा सुवासा वस्त्रो वस्त्रम समर्पयामि। वस्त्रांतेन यज्ञोपवीतम, भगवान भोलेनाथ को जनेऊ पहना दीजिएगा। ओम यज्ञोपवीतम परमं पवित्रं प्रजापतेः सहजं पुरुषादायो समगणं प्रतिमो सुप्नं यज्ञोपवीतं बलवसुतेजः। यज्ञोपवीतम समर्पयामि। यज्ञोपवीतांतेन जलाचमनीयम, एक आचमनी जल छोड़ दीजिएगा। भगवान भोलेनाथ को चंदन लगा दीजिएगा, भस्म का लेपन कर दें। ओम त्वांगंधर्वाय भगवान् त्वां बृहस्पतिः त्वामोकते सोमो राजा विद्वान् क्षमादेवच्युत। सांब सदा शिवाय नमो नमः। चंदगंधनानुलेपनम। ओम त्रायुखं सांब सदा शिवाय नमो नमः। भस्मानुलेपनं समर्पयामि। उपरांतर्गतेन अलंकरणार्थे अक्षतान् चावल चाहिए। चावल के 108 दाने भगवान शिव को अपनी कामना कर, बाबा से प्रार्थना कर समर्पित करें। अक्षन्नमीमदं जव प्रिया यतो गतो यतो गतसुवानवो प्राणविषयामतीतो जान्वन्द्रते हरि। सांब सदा शिवाय नमः। अक्षतान् समर्पयामि। काले तिल भगवान शिव को समर्पित करेंगे। ओम व्रीहयश्च मे जवाश्च मे माकाश्च मे तिलाश्च मे मुद्गाश्च मे गल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे वसूराश्च मे जगनेन कल्पन्ताम्। सांब सदा शिवाय नमः। 21 दाने गेहूं के भगवान शिव को। अन्नपतेन्नश्चनो दह्यनमी वसुस्मिनः प्रपितातारन्तारकोर्जन्नो देहि द्विपदे सञ्चतुष्पदे। गुलाब के या अन्य लाल पुष्प, जो भी लाल पुष्प आपके पास में हो, वो समर्पित करें। पुष्प ना हो तो पुष्प की पंखड़ी बाबा को भाव से समर्पित करें। माल्यादीनि सुगन्धिनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यत। बिल्वपत्र 7 बाबा को समर्पित करेंगे। ओम नमो बिल्विने च कवचने च नमो वर्मणे च परोदने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च। शमी के पत्र 7। ओम मंगलानां च समनीं समनीं च दुष्कृतां पापापहारणीं धन्यां प्रपद्येऽहं समीं शुभाम्। धतूरा 1 बाबा को समर्पित करेंगे। ओम ओखदयः समवदन्त सोमेन सह राज्ञा च स्मै कृणोतु ब्राह्मणस्तको राजन् पारयामसि। काली मिर्च 21 नग बाबा को समर्पित करेंगे। ओम ज औषधीः पूर्वा जाता देवी मृतयुगं पुरामणेनु पुरामहं सततधामानि सप्त च। कमलगट्टे 5 नग बाबा को समर्पित करेंगे। ओम श्री श्रीशते लक्ष्मी च पत्न्यां बहोरात्रे पार्श्वेन कृतराणि रूपमस्मिनो व्यातं माष्टण्यकाणां मयि सर्वलोकं मयि खाण। सांब सदा शिवाय नमो नमः। दुर्वांकुरान दूबा का अंकुर भगवान भोलेनाथ के लिए अर्पित कीजिएगा। ओम कांडात कांडात प्ररोहन्ति वरुगः वरुगस्परीरेवानो दूर्वे प्रतनुसहस्रेण सतेन च। सांब सदा शिवाय नमः। दुर्वांकुरान समर्पयामि। नाना परिमल द्रव्यम अबीर गुलाल भगवान भोलेनाथ के लिए चढ़ाएं। ओम हिरव भोगैः सांब सदा शिवाय नमः। नाना परिमल द्रव्यम समर्पयामि। नाना परिमल द्रव्यांतेन सुगंधि द्रव्य इत्र चढ़ाइएगा भगवान भोलेनाथ को। ओम त्र्यंबकम यजामहे सुगन्धिं पुष्टिवर्धनं मारुवारुग्वन्दनामृतमुक्षीयमावृतात्। सांब सदा शिवाय नमः। सुगंध द्रव्यम समर्पयामि। उपरांतेन धूप दीप का आदर्श बता दीजिएगा। ओम वनस्पति रसोद्भूतो गंधाढ्यो गंधोत्तमा क्रिया सर्वदेवानां धूपोऽयं प्रतिगृह्यता। हस्तौ प्रक्षालनम, हाथ धो लीजिएगा। हाथ धुल करके भगवान भोलेनाथ को भोग लगाइएगा। आम्नाभ्यायासी दन्तरक्षको विष्णोद्योः समवर्तता पृथिव्यामो मृदता सूत्रा तथा लोकामकल्पयन्। सांब सदा शिवाय नमः। नैवेद्यम समर्पयामि। ग्रास मुद्रा दिखाइएगा। प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, समानाय स्वाहा, उदानाय स्वाहा। जलाचमनी करिएगा 4 बार। ओम ब्रह्मणे नमः। मध्य पाणि मुत्रा पोषणम प्रक्षालनम आचमनीयम जलम समर्पयामि। अपने दोनों हाथों की अनामिका उंगली में चंदन लगा करके चढ़ा दीजिएगा। ओम अग्गुं सुनाते अकोसुः व्रजतां गन्धते सोमदमुपदाय रसोऽश्युतः। भगवान भोलेनाथ को फल चढ़ा दीजिएगा। ओम जाहा फल फलनीर्जाय फलाय उपाजाय चपणिः बृहस्पति प्रदोस्तानो मुञ्चन्त गोङ्गतः। ऋतु फलम समर्पयामि। तांबूलम लौंग इलायची पान भगवान भोलेनाथ को चढ़ा दीजिए। ओम जत्पुरुखेण उपरांतेन द्रव्य दक्षिणा चढ़ा दीजिएगा। ओम जदत्तं जत्परादानं जत्पूतं जाच दक्षिणा सांब सदा शिवाय नमः। द्रव्य दक्षिणायाम समर्पयामि। नमस्कारान प्रार्थयित। हाथ में अक्षत पुष्प लेकर के देवाय देव महादेव भगवान भोलेनाथ से क्षमा प्रार्थना करें। हे बाबा भोलेनाथ, आज हमने शिवरात्रि के पावन पर्व पर सायंकालीन वेला में बड़े भाव से प्रेम से विनय पूर्वक आपका अभिषेक किया से स्वीकार करें। हमसे जो भी त्रुटियां हुई हों, गलतियां हुई हों, उन सभी को क्षमा करते हुए मैं आशीर्वाद प्रदान करें। ओम कर चरण कृतम वा कायजम कर्मजम वा श्रवण नयनजम वा मानसम वा अपराधम विहितम विहितम वा सर्वमेतच्छमस्व। जय जय करुणाब्धे श्री महादेव सांब सदा शिवाय नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थम नमस्कारान् समर्पयामि। एक आचमनी जल छोड़िएगा। ओम अनेन कृतेन सांब सदा शिव रुद्रदेवता उत्तर पूजन प्रियता नमः। सांब सदा शिवार्पणमस्तु। बोले भोलेनाथ भगवान की जय। प्रणाम कर लीजिएगा। आरती का दीपक प्रज्वलित कर लेंगे। बड़े भाव से प्रेम से सभी लोग मिलजुल करके देवाय देव महादेव भगवान भोलेनाथ की पावन मंगल में आरती में सम्मिलित होंगे। आरती की तैयारी है। आरती का दीपक सभी प्रज्वलित करें। बाबा की आरती बहुत धूमधाम से आनंद से करिए। पावन शिवरात्रि का अवसर है। दीपक प्रज्वलित करें। एक पुष्प में सभी प्रकार के चंदन लगा करके उस आरती वाली थाली में चढ़ा दीजिएगा। दीपक के पास में आसन के नीचे जल छोड़ करके नेत्रों से लगाएं। प्रणाम करने के बाद आरती करेंगे। ओम ज्वालामालिन्यै नमः। ज्वालाकरालमत्युग्रमशेषा सरसूदनं त्रिशूलं पातनो भीतिर्भद्रकाली नमोस्तुते। ज्वालामालिन्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। ओम चन्द्रमा मनसो जातचक्षुः सूर्यो जायत श्रोत्राद्वायु च प्राणि च मुखादग्निराजायत। जय शिव ओंकारा भोले भज शिव ओंकारा। ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ महाशिव हरे दारा। ओम हरे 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 महादेव। एकानन चतुरानन पंचानन राधे भोले पंचानन राधे। हर सासन गरुड़ासन गरुड़ासन रसवान साजे। ओम हरे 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 महादेव। दो भुज चार चतुर भुज दस बुद्धि अति सोहे बोले दस बुद्धि अति सोहे। तीनों रूप निरखता बोले तीनों रूप निरखता त्रिभुवन जन मोहे। ओम हरे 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 महादेव। अक्षमाला वनमाला मुनिमाला धारी बोले मुनिमाला धारी। त्रिपुरारी कसारे, त्रिपुरारी कसारे करमाला धारे। ओम हरे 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 मारे। श्वेतांबर पीतांबर बादांबर अंगे, बोले बादांबर अंगे। सनकादिक गरुड़ादिक, सनकादिक ब्रह्मादिक भूतादिक संगे। ओम हरे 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 मारे। कर के मत कमंडल चक्र त्रिशूल धरता, बोले चक्र त्रिशूल धरता। जग करता जग हरता, जग करता जग हरता, जग पालन करता। ओम हरे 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 महादेव। ब्रह्मा विष्णु सदा शिव जानती अविवेका, बोल जानती अविवेका। प्रणय अक्षर के माते, ओम अक्षर के माते, ये तीनों एका। ओम हरे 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 महादेव। काशी में विश्वनाथ विराजे, नदी ब्रह्मचारी, बोले नदी ब्रह्मचारी। इते उठ दर्शन पावत, रुचि रुचि भोग लगा महिमा दीवानी। ओम हरे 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 महादेव। गुणी स्वामी जी की आरती जो कोई नर गावे, बोले जो कोई नर गावे। कहते शिवानंद स्वामी जपत हर स्वामी, सुख संपत्ति पावे। ओम हरे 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 महादेव। जय शिव ओंकारा, बोले भज शिव ओंकारा, बोले पानी भज का प्यारा, बोले ऊपर जलधारा, बोले ओढ़े लगे चाला, बोले भाग पियने वाला, बोले तीन नयन वाला, बोले एक नयन वाला, बोले भक्तन प्रतिवाला, बोले मैं को यम प्यासा। ब्रह्मा विष्णु सदा शिव, बोले बोले नाथ महाशिव, हरे राधे धारा। ओम हरे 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 महादेव। कर्पूरे गौरव करुणावतार, संसार सार मुझे सदा भवानी अच्युतम जय नारायण, कृष्ण दामोदर वासुदेव हरे हरे राम हरे राम हरे हरे, हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे, हरे राम हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे। विश्वनाथ भगवान की जय, कुबेश्वर महादेव की जय। जल आचमनी कर दीजिएगा, नीचे रख दीजिए थाली, हाथ धोकर के चावल फूल रखें। जलेन शीतलीकरणम पुष्पै देवाभिवंदनम आत्माभिवंदनम देवतम दद्यात हस्तौ प्रक्षालनम मंत्रपुष्पांजलिम हरि ओम ओम जगनेन जगमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते अनागमहिमानः ओम राजाधिराजाय प्रसह्य साहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। ओम स्वस्ति साम्राज्यं भोज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्याय स्यात् सार्वभौमः सार्वायुक्यान्तार्धात् परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराडति तदप्यै सलोको विगीतो मरुतः परिवेष्टारो मरुतस्यावसंग्रहि आवेक्षितस्य कामप्रे विश्वे देवा। सभा सदति। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्वातो सम्बाहुव्याम् भूमि जनयन् देव एकः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। हरि ॐ गणयम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरी प्रचोदयात्। हरि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया देवा गृहिणा परमेश्वर। साम्ब सदाशिवाय नमो नमः। चरणारविन्दे सूक्ष्मा पूर्वक मंत्र पुष्पांजलिं समर्पयामि। अपने स्थान पर आदि परिक्रमा कर लें। यानि कानि च पापानि जन्मान्तरकृतानि च सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे। बोले भोलेनाथ भगवान की जय। धर्म की जय हो। अधर्म का नाश हो। प्राणियों में सद्भाव हो। विश्व का कल्याण हो। गौ माता की जय हो। भारत माता की जय हो। सत्य सनातन धर्म की जय हो। आज के आनंद की जय हो। परमानंद की जय हो। कुबरेश्वर धाम की जय हो। बाबा भोलेनाथ की जय हो। कल्लू जी महाराज की जय हो। पूज्य सदगुरुदेव भगवान की जय हो। हर हर महादेव। श्री शिवाय नमस्तुभ्यं। अपने अपने स्थान पर विराजमान हो जाइएगा। त्राहि मां पार्वती नाथ सर्वपापहरो भव। मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर। पूजितं मया देव परिपूर्णं तदस्तु मे। यदक्षरपदभ्रष्ट मात्राहीनं च यद्भवेत् सर्वं जम्बितं देव प्रसीद परमेश्वर। गतं दुःखं गतं पापं गतं दारिद्र्यमेव च। आगता सुखसम्पत्ति पुण्योऽहं तव दर्शन। साम्ब सदाशिवाय नमः। क्षमा प्रार्थना पूर्वक नमस्कारान् समर्पयामि। पुनः अक्षत लीजिएगा, भगवान भोलेनाथ के ऊपर चढ़ा करके विसर्जन करते जाएंगे बड़े भाव से। ओम यान्तु देवगणा सर्वे पूजा मादाय मामिकीम इष्टकामार्थ सिद्ध्यर्थं पुनरागमनाय च। ओम गच्छ गच्छ सुरश्रेष्ठ स्वस्थाने परमेश्वर इष्टकामार्थ सिद्ध्यर्थं पुनरागमनाय च। साम्ब सदाशिवाय नमः। पराथला दीजिएगा। कैलास भव बोलो भोलेनाथ भगवान की जय हो। हर हर महादेव। हर हर महादेव। हर हर महादेव। भगवान देवाधिदेव महादेव का सुंदर श्रावण की शिवरात्रि का ये पवित्र अभिषेक अभी विराम की ओर जा रहा है। आज आप और हम सब ने, संपूर्ण सनातनियों ने इस पवित्र पार्थिव शिवलिंग अभिषेक को अपने अपने घर पर किया है। अभी आप जो पार्थिव शिवलिंग का निर्माण हुआ है उसको भाव से महाराज जी ने मंत्र द्वारा विसर्जन करवाया। आप भी उसको कहीं दूर तालाब सरोवर के किनारे पानी बहुत है, जलवृष्टि हो रही है, ऐसी जगह ना जाएं। अपने ही घर में कोई जलाशय हो उसके अंदर या गमले में कहीं पर भी विसर्जन का क्रम रखेंगे। भाव से बाबा को विनय करते हुए और बहुत आनंद के साथ आप सभी ने सुंदर अभिषेक किया। बाबा आप सबकी झोलियाँ खुशियों से भरे, खूब वैभव धन लक्ष्मी संपदा सब दे और खूब खूब जिस कामना से आपने बाबा का अभिषेक किया है, मेरा ओघड़दानी, मेरा शंभू, मेरा त्रिकालदर्शी, मेरा कैलाशी अविनाशी, मेरा शिव आप सबकी झोलियाँ खुशियों से भरे। एक बार साधुवाद के साथ श्री शिवाय, श्री शिवाय, श्री शिवाय, श्री शिवाय नमस्तुभ्यं। हर हर महादेव हर।